व्यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णां शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकोशेवासं श्रीवत्साङ्गं भक्षितोपासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुर्वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरेक्षणं सारवक्षस्थलकौस्तुभाश्रियं नमामि विष्णुं शिरसा चतुर्भुजं वंशे विभूषितकरार्णवनीरदावात् पीताम्बराधरणबिम्बफलाद्धरुष्टात् पूर्णेन्दु सुन्दरमुखाद्धरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वं न जाने त्वमेव माता च पिता त्वमेव बन्धुश्च गुरुः त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव कान्तास्ते पुरुषोत्तम फणिपति शय्यासनं वाहनं वेदात्मा वियगेश्वर यवनिका माया जगन्मोहिनी ब्रह्मेशादिशुरप्रदस्तदयिता त्वद्दासदासी गणः श्रीरित्ते पतनामते भगवती ब्रह्म कथत्वां वयं यस्यास्ते महिमानमात्मनैव त्वद्वल्लभोऽपि प्रभुर्नालं मातुमिया त्वया निर्वधि नित्यानुकूलं स्वतः तां त्वं दासेति प्रपन्नेति च त्वस्यामहं निर्भयो लोकैकैश्वरलोकनाथ दयिते दन्ते दयान्ते विदन् ईशत्वत्करुणा निरीक्षण सुधा सन्दृक्षणाद् रक्षते नष्टं प्राक्तलभतस्त्रिभुवनं सम्प्रत्यनन्तोद्वयम् श्रेयो न हरविन्दलोचनमनः कान्ताप्रसादादृते संसिक्तक्षरवैष्णवान्धशृणां सम्भाव्यते करीचिति कान्तानन्तमहाविभूति परमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म तत्त्वप्रियः प्रियतरं रूपं यदत्यद्भुतं यन्नन्नानि यथा सुखं विरहतो रूपाणि सर्वाणि ता न्यावुशैरनुरूपरूपविभुवैर्गाढोपगूढानि ते आकारास्त्रसम्पन्नान् मरविन्दनिवासिनीम् अशेष जगदश्रितिं वन्दे वरवल्लभाम् आकारस्त्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेष जगदश्रितिं वन्दे वरवल्लभाम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रद हरिहर ब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिविमुक्तां सदां शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतरांशुगगन्ध्यमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् हरि ओं प्रकृतिं विकृतिं विद्यां सर्वभूते तत्प्रदां श्रद्धां विभूतिशुरभि नमामि परमात्मिकां वाचं पद्मालयं पद्मां शुचिं स्वदां सदां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टविभावरीम् अदितिं च तिथिं दीप्तां वसुधां वसुधारिणीं नमामि कमलाकान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रां परां बुद्धि अनगां हरिवल्लभाम् अशोकां मृतादीप्तां लोकशोकविनाशिनीं नमामि धर्म